ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वरप्रकरणे प्रत्ययस्वरप्रकरणं पठन्तः स्मः। प्रकृते तत्र अस्य प्रत्ययस्वरप्रकरणस्य द्वितीयः पाठः अस्माकं क्रमे गतपाठः सम्पन्नः। अस्मिन् द्वितीये पाठे सर्वादौ वयं सूत्रं पठितवन्तः सावेकाचस्तृतीयादिर्विभक्तिः इति। तत्र विगतपाठे अस्य सूत्रस्य अस्माभिः अर्थः उदाहरणञ्च दृष्टं। गतपाठे तु प्रत्युदाहरणानि चर्चितानि। अर्थः आसीत् सौ यः एकाच् ततः परा तृतीयादिर्विभक्तिः उदात्ता भवति वाचा विरूपः। ततः प्रत्युदाहरणं दृष्टं सौ किं राज्ञेति एकाचोऽपि राजशब्दात् परस्य मा भूत् राज्ञो नुते एकाचः किं विधत्ते राजनीत्वे तृतीयादिः किं न ददर्शवाचम् इति इमानि दलकृत्यानि अत्र चर्चितानि दृष्टानि। समीचीनं। ततः सूत्रं पठितम् अन्तोदात्तादुत्तरपदादन्यतरस्यामनित्यसमासे इति। अस्य सूत्रस्य अर्थः दृष्टः। नित्याधिकारविहितसमासादन्यत्र यदुत्तरपदम् अन्तोदात्तम् एकाच् ततः परा तृतीयादिर्विभक्तिः उदात्ता वा स्यात् परमवाचा इति उदाहरणं साधितम्। ततः सूत्रं पठितम् अञ्चेश्छन्दस्य सर्वनामस्थानम् इति। अञ्चेः परा विभक्तिः उदात्ता इत्युक्तम्। तत्र असर्वनामस्थानविभक्तिः उदात्ता भवति। इन्द्रो दधीचः चाविति पूर्वपदान्तोदात्तत्वं प्राप्तं। तृतीयादिरिति अनुवर्तमाने असर्वनामस्थानग्रहणं शस् परिग्रहार्थम् इति च सूत्रस्य प्रयोजनं प्रदर्शितं। प्रतीचो बाहून् इति च उदाहरणं तत्र दर्शितम्। उदाहरणान्तरं ततः सूत्रमग्रे पठितम् ऊडिदं पदाद्यप्पुम्रैद्युभ्यः इति। अस्य सूत्रस्य अर्थः दृष्टः। एभ्यः असर्वनामस्थानविभक्तिः उदात्ता पृष्ठौहः पृष्ठौहा इति उदाहरणद्वयं दृष्टं। ततः वार्तिकमत्र पठितम् ऊठ्युपधः ग्रहणं कर्तव्यं। नाम उपधः भूतः एव ऊठ अत्र ग्राह्यः, न तु अन्ते विद्यमानः ऊठ इति। इह मा भूत् अक्षत्युवा अक्षत्युवे इति तत्र विचारः कृतः। तदनन्तरम् इदम् इत्यस्य एभिर्निभिर्नृतमः इति पठितं। पुनः तत्र भाष्यसिद्धान्तविशेषः पठितः, नाम प्रतिषेधः एकः पठितः। अन्वादेशेन अन्तोदात्तादित्यनुवृत्तेः न च तत्र अन्तोदात्तताप्यस्तीति वाच्यम् इदमोन्वादेशेषनुदात्तस्तृतीयादौ इति सूत्रेण अनुदात्तस्य अशो विधानात् प्रते बभ्रू माभ्याङ्गा अनु पद्दन्नो मासृन्निषसन् इति षट्पदादयः पद्भ्यां भूमिः दद्भिर्न जिह्वा न सो प्राणाः अहरहर्जायते मासि मासि मनश्चिन्मे हृद अपां फेनेन। पुम् इत्यस्य उदाहरणम् अभ्रातेव पुंसः। रै इत्यस्य राया वयं रायोद्धर्ता विवस्वतः। दिव् इत्यस्य
उपत्वाग्ने दिवे दिवे इति क्रमशः इमानि उदाहरणानि दृष्टानि। किञ्च पदादयः प्रकृते षडेव भवन्ति इति च अपि तत्र अस्माभिः विशेषेण अर्थः कृतः, अर्थः दृष्टः, नाम सिद्धान्तः दृष्टः। ततः आम्, गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थन् आसन्। अन्वादेशे नेति अत एव सावेकाचः इत्यपि स्वरो न, यदि स्यात् तर्हि इह अन्तोदात्ताधिकारो व्यर्थः स्यात्। अतएव सावेकाचः इत्यपि नैव प्रते बभ्रू इति भिन्नारिक अन्वादेशप्रदर्शनार्थं माभ्याम् इत्यत्रोक्ता। माभ्याम् इति अत्र पूर्वार्धर्चे बभ्रूशब्देन उक्तयोः इह इदमापरामर्शेऽपि अन्वादेशोऽस्ति एव। अन्वादेशश्च कथितानुकथितमात्रं न तु कथितस्य इदमैव अनुकथनमिति भाष्योक्तेः। षट्पदादयः इति न तु ततः परे एकाच इत्यनुवृत्तेः। अतः एव तत्र षडेव गृह्यन्ते, यतः ततः परतः अनेकाचः वर्तन्ते इति कृत्वा तेषां ग्रहणम् अत्र न भवति इति। क्व पद्दन्नो मास् इत्यादि सूत्रे इति बहवः। समीचीनम् इति एतावान् विशेषः गते पाठे पठितः। अयं द्वितीयः पाठः प्रत्ययस्वरप्रकरणस्य अस्माकं क्रमे प्रवृत्तः अभूत्। अधुना तावत् प्रत्ययस्वरप्रकरणस्य तृतीयः पाठः अस्माकं क्रमे आरब्धः भवति। तत्र अग्रिमं सूत्रं पठ्यते। तद्धिसूत्रम् एवं भवति। व्याख्याता इङ्गितं करोति अष्टनो इत्युक्त्वा मूले पश्यामश्चेत् अष्टनो दीर्घात् इति भवति। तत्र इतः पूर्वं यत् सूत्रं पठितम् 170-तमं सूत्रं, ततः साक्षात् अग्रिमम् अव्यवहितमेव इदं सूत्रं भवति। अष्टनः इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। दीर्घात् इत्यपि पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। अञ्चेश्छन्दस्य सर्वनामस्थानम् इत्यतः असर्वनामस्थानम् इत्यनुवर्तते। कर्षात् पदो घञोन्त उदात्तः इत्यतः उदात्तः इत्यनुवर्तते। सावेकाचस्तृतीयाद्विभक्तिः इत्यतः विभक्तिः इति अनुवर्तते। तत्र शसादिर्विभक्तिः उदात्ता इति मूले सूत्रार्थः उच्यते। व्याख्याता कथयति दीर्घान्तात् अष्टनः परा, तादृश अष्टनशब्दः यः दीर्घान्तः भवति ततः परा सर्वनामस्थानविभक्तिः उदात्ता। सर्वनामस्थानविभक्तेः उदात्तत्वं भवति इति भावः। झल्युपोत्तमम् इत्यस्यापवादः अष्टनशब्दः घृतादित्वात् अन्तोदात्तः। तेन उत्तरार्थम् अनुवर्तमानस्य अन्तोदात्तात् इत्यस्य इहापि नान्वयः। एवं खलु, घृतादित्वात् प्रवृत्ते तस्य घृतादीनाञ्चेति पूर्वं पठितं खलु फिट् सूत्रेषु इति स्मरामि। अतः तत्र अन्तोदात्तात् इत्यस्य प्रकृते अन्वयः न भवति। घृतादित्वात् अन्तोदात्तः इति कथयति खलु। तेन, पुनः पठामि पङ्क्तिं, तेन उत्तरार्थम् अनुवर्तमानस्य अन्तोदात्तात् इत्यस्य इहापि नान्वयः, नाम अन्वयः नास्ति इति कथयति। परन्तु घृतादित्वात् अन्तोदात्तः अयं शब्दः वर्तते इति चापि कथयति। एवं खलु, यदि अन्तोदात्तविषयः एकत्र अपरत्र च तस्य विषयस्य अभावः इत्येवं किमपि अभविष्यत्
तर्हि भेदः ईषद् अथवा अत्र अनुवृत्तेः असम्बन्धस्य प्रयोजनं वक्तुं शक्यते स्म। अस्तु, पश्यामः। उदाहरणम् आदौ पश्यामः। अष्टाभिर्दशभिः इत्यस्ति। तत्र अष्टन इति शब्दात् भिस् इति प्रत्ययः भवति। तत्र अष्टन आविभक्तौ आत्वं भवति खलु। ततः प्रकृते अष्टनो दीर्घात् इत्यनेन भिस् इति विभक्तेः उदात्तत्वं भवति। नाम भि इत्यत्र यः विद्यमानः इकारः तत्र उदात्तता भवति। ततः शेषनिघातः भवति। अष्ट इत्यत्र अनुदात्तता श्रूयते। समीचीनं। व्याख्याता कथयति दीर्घात् किम् अष्टभिः। अत्र दीर्घः नास्ति इति कृत्वा प्रकृते विभक्तेः उदात्तता अपि न भवति। इह झल्युपोत्तमम् इति स्वरः। नाम तेन स्वरव्यवस्था अत्र उच्यते। ननु च अत्रापि अष्टन आविभक्तौ इत्यनेन भवितव्यं तद्विधौ विकल्पस्य अभावात् इति चेत् सत्यम्। इदमेव दीर्घग्रहणम् अष्टनः आत्वविकल्पं ज्ञापयति। नित्येत्वात्वे व्यावर्त्याभावात् दीर्घग्रहणम् अनर्थकं स्यात्। कृतात्वस्य षट्संज्ञां च ज्ञापयति। अन्यथा ह्यात्वपक्षे सावकाशो अष्टनस्वरः परत्वात् अनात्वपक्षे षट्स्वरेण बाधिष्यते इति किं दीर्घग्रहणेन। दीर्घग्रहणविषये चर्चा प्रकृते कृता वर्तते। अयं विचारः अस्माभिः पूर्वमपि पठितः वर्तते, परन्तु तेन विचारेण स्वरविचारस्य सम्बन्धम् उपस्थाप्य तत्र नाम स्वरविचारेण सम्बन्धम् उपस्थाप्य विचारः अधुना अस्माभिः पठितः भवतु। नाम मूले अनुक्तः परन्तु मूलसम्बद्धः अयं विचारः यावत् शक्यं यथामति अवगन्तुं तत्र यत्नः विधेयः। अग्रे सूत्रम् अस्ति। तत्र शतुरनुमो नद्यजादि इत्यस्ति। सूत्रस्य पदच्छेदमादौ पश्यामः। शतुः इति षष्ठीविभक्तेः एकवचनं, क्षन्तव्यं पञ्चमीविभक्तेः एकवचनम्। अनुमः इत्यपि पञ्चमीविभक्तेः एकवचनं। नद्यजादि इति प्रथमाविभक्तेः द्विवचनान्तं भवति। समीचीनं। ननुम् अनुं तस्मात् अनुमः इति अस्ति। आदिः यस्य सः अजादिः। नदी च किं नैव सत्यम्। आदौ बहुव्रीहिपरतया विग्रहः कर्तव्यः। ततः नदी च अजादिश्च नद्यजादी। एवं बहुव्रीहिगर्भेतरेतरयोगद्वन्द्वः प्रकृते भवति। प्रकृते तदेव अन्तोदात्तादुत्तरपदादन्यतरस्यामनित्यसमासे इत्यतः अन्तोदात्तात् इत्यनुवर्तते। अञ्चेश्छन्दस्य सर्वनामस्थानमित्यतः असर्वनामस्थानमित्यनुवर्तते। कर्षात् ततो घञोन्तोदात्तः इत्यतः उदात्तः इत्यनुवर्तते। सावेका च तृतीयादिर्विभक्तिः इत्यतः विभक्तिः इति च अनुवर्तते। सूत्रार्थः द्रष्टव्यः। किं कथयति? अनुं यः शत्रुप्रत्ययः तदन्तात् अन्तोदात्तात् परा नदी अजादिश्च शसादिर्विभक्तिः उदात्ता स्यात्। नदी अजादिश्च शसादिर्विभक्तिः उदात्ता स्यात्। नाम
नुम् रहितः यः शत्रुप्रत्ययः तदन्तात् अन्तोदात्तात् शब्दात् परतः नदीसंज्ञकः शब्दः अथवा तृतीयादिः विभक्तिः अजादिः यदि भवति तस्याः उदात्तता भवति इति भावः। सम्यक् उदाहरणं पश्यामः। किमुच्यते? अच्छा रवं प्रथमा जानति। अच्छा रवं प्रथमा जानति। जानति इत्यत्र अस्ति विचारः। ज्ञाजनोर्जा इति जादेशः श्नाभ्यस्तयोरातः इति श्नाकारलोपः। सम्यक् नाम ज्ञाधातोः तदेव शत्रुप्रत्ययः श्ना इति विकरणप्रत्ययः आयाति, जा इति आदेशः भवति, जानत् इति सिद्ध्यति, प्रकृते नुं न भवति, निमित्तानि न सन्ति इति कृत्वा। समीचीनं। तर्हि आम्, अत्र स्त्रीत्वविवक्षायां ङि प्रत्ययः भवति। सुप्रत्ययः तस्य हल्ङ्यानिना सोर्लोपः भवति। प्रकृते नुं रहितः शत्रुप्रत्ययः वर्तते, अन्तो दात्तता तस्य वर्तते, एवं खलु। ततः परतः नदीसंज्ञा भूतः ईकारः अस्ति एव। प्रत्ययस्वरेण च शत्रु इत्यस्य अकारः अन्तोदात्ततां भजते। अतः ङीप् इत्येतस्य अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्तः प्राप्तः भवति। ततः प्रकृतसूत्रेण शत्रुनुमो नद्यजाति इत्यनेन उदात्तता भवति। ततः शेषनिघातः भवति। ति इत्यत्र तु तदेव उदात्तता जाता, परन्तु ततः पूर्वं जा अपि च न इत्यनयोः अचोः तत्र अनुदात्तविधानं भवति इति। एवं खलु। ततः उदात्तादनुदात्तस्य स्वरितः इत्यादयः विषयाः अपि अत्र प्रवर्तन्ते। समीचीनम्। इति तु नाम अनुं यः शत्रुप्रत्ययः तदन्तात् अन्तोदात्तात् परा या नदी, एवं खलु। तर्हि यत्र ति इत्यत्र विद्यमानः यः ई तस्य नाम नदीसंज्ञा खलु विधीयते, तस्य उदात्तविधानम् अस्माभिः अधुना पठितम्। इदम् अजादौ शसि विभक्तौ परतः इत्यस्य उदाहरणविषये अपि नाम एतस्य उदाहरणमपि दीयमानमस्ति वा अग्रे इति द्रष्टव्यं खलु। यतः सूत्रार्थः अनुं यः शत्रुप्रत्ययः तदन्तात् अन्तोदात्तता नदी अजादिश्च शसादिर्विभक्तिः उदात्ता स्यात् इति खलु उच्यमानमस्ति। अच्छारवं प्रथमा जानति कृण्वते इत्यस्ति अग्रे। अत्र कः विचारः इति पश्यामः। व्याख्याता किं कथयति? अत्र प्रत्ययस्वरेण, अत्र नाम जानति इत्यत्र प्रत्ययस्वरेण शत्रन्तम् उदात्तम्। अस्तु। कृण्वते धिन्वि कृण्व्योर्राचा, नाम कृञ्हिंसायाम् इति भवति। ततः शत्रुप्रत्ययः श्नु इति विकरणप्रत्ययः। ततः शत्रु इत्यस्य रेफस्य यण् भवति, अणत्वं कृत्वा कृण्वत् इति भवति। ततः चतुर्थीविभक्तेः एकवचने ङे इति प्रत्ययः भवति। कृण्वत् ए। प्रकृते नुं रहितः शत्रुप्रत्ययः वर्तते, अन्तोदात्तता च तस्य वर्तते। अतः ततः परतः शसादिः विभक्तिः या वर्तते ङे सा च अजादिः वर्तते इति कृत्वा शत्रुनुमो नद्यजाति इत्यनेन उदात्तता भवति। ततः शेषनिघातः भवति। नाम अनुदात्तं पदमेकवर्जम् इति भवति। व्याख्याता किं कथयति? धिन्वि कृण्व्यो रच, अनयोः अकारोन्तादेशः स्यात् उप्रत्ययश्च शब्विषये। कृण्वत् इत्यत्र खलु कथयन्नस्ति एषः। कर्तरिसार्वधातुके परे धिन्व कृण्व
एवं खलु। परन्तु प्रकृते कृण्व इति धातुः गृहीतो वा अस्तु, व्याख्यात्रा कृण्वधातोः उप्रत्ययः भवति, अङ्गस्य च अकारादेशः भवति इति। एवं खलु। तर्हि प्रकृते उदाहरणं तत्र धिनोति, धिनुतः धिन्वति इति भवति। कृणोति इति उदाहरणं तत्र प्रदीयते। तर्हि एवं चेत् व्याख्यातुः अनुसारं प्रकृते धातुः कृण्व इत्येव ग्राह्यः। अतः तत्र एषा व्यवस्था द्रष्टव्या। तर्हि कृञ् हिंसायाम् इति धातुः श्नु विकरणः यः वर्तते तेनापि सिद्धिः भवितुम् अर्हति। अतः उभयथापि अत्र चिन्तयितुं शक्यते इति अहं चिन्तयामि। भवतु। अग्रे पृच्छति मूले अन्तोदात्तात् किम् इति। तत्र प्रत्युदाहरति दधति, कथयति अभ्यस्तानामादिः इत्याद्युदात्तः। एतेन सूत्रेण आद्युदात्तता तत्र भवति। एतच्च अस्माभिः पूर्वं पठितं वर्तते सूत्रम्। अतः प्रकृते अन्तोदात्तता न भवति इति कृत्वा दधत् इ इत्यवस्थायां प्रकृतसूत्रस्य प्रवृत्तिर्न भवति। नाम शतुरनुमो नद्यजाति इत्यनेन परतः विद्यमानः नदीसंज्ञकः यः वर्तते इ तस्य उदात्तता न भवति इति भावः। समीचीनं। ततः अग्रे पृच्छते अनुमः किं तुदन्ति इत्यस्ति। व्याख्यातः कथयति तुदादित्वात् छः, नाम श इति विकरणप्रत्ययः इति भावः। तुदादित्वात् शः। ततः आच्छीनद्योर्नुम् इति, नाम प्रकृते नुम् अस्ति खलु। सूत्रे तु उक्तम् अनुमः नद्यजाति। अतः नुम् अस्ति इति कृत्वा प्रकृते तुदन्ति इत्यत्र इ इत्यस्य उदात्तत्वं न भवति इति। समीचीनं। ततः अग्रे प्रत्युदाहरणे द्व्यङ्गविकलतां प्रतिहरति एकादेशोत्तरोदात्तः इति। पश्यामः किमुक्तम् एकादेशः अत्र उदात्तः। तत्र व्याख्यातः कथयति पश्यन्तु। एकादेशोत्तरोदात्तः इति मूले उक्तं खलु। एकादेशः अत्र उदात्तः। अदुपदेशात् परत्वात् छतुः लसार्वधातुः इति निघातः। कथयति व्याख्याता तुदन्ति इत्यत्र शे कृते तस्मात् परस्य शतुः अदुपदेशात् परत्वात्, एवं खलु। अकारात् परतः वर्तते। श इत्यत्र अकारः वर्तते। तास्यनुदात्तिं गितुदुपदेशाल्लसारधातुमन्यमनोः। सम्यक्। इति निघाते। सम्यक्। नाम अनुदात्तत्वं भवति इति भावः। एकादेश उदात्तेनुदात्तः इति उदात्तत्वम्। उभयोः एकादेशः जायते खलु। अतः उदात्तत्वं भवति। अस्मिन् कर्तव्ये तस्य असिद्धत्वात्। उदात्ते कर्तव्ये एकादेशस्य असिद्धत्वात्, नाम तस्य एकादेशस्य असिद्धत्वं नास्ति। अनुम् इति प्रतिषेधः ज्ञापकात्, नाम प्रकृतसूत्रे अनुम् इति प्रतिषेधकारणादेव तत्र असिद्धत्वं नोच्यते। न हि एकदेशस्वरेण विना शत्रन्तं सनुम्कम् अन्तोदात्तं भवति। एकादेशस्वरं विहाय शत्रन्तं यद् भवति तस्य सनुम्कम् अन्तोदात्तत्वं न भवति इति कृत्वा प्रकृते या एषा विकलता आगता आसीत्, नाम असिद्धत्वं भवति, तस्याः विकलतायाः परिहारः प्रकृते कृतः। मूले उक्तस्य च अस्य विषयस्य एतावान् अभिप्रायः अत्र भवति इति
अस्ति अत्र कश्चन विशेषः। इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति उदात्तयणो इति। मूले पश्यामश्चेत् उदात्तयणो हल् पूर्वात् इति भवति। सम्यक्। तत्र उदात्तयणः पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। हल् पूर्वात् इत्यपि पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। सम्यक्। प्रकृते कथं विग्रहः तन्नाम उदात्तश्चासौ यण च उदात्तयण। हल् पूर्वात् हल् पूर्वं यस्य सः हल् पूर्वः तस्मात् हल् पूर्वात् इत्येवं विगृह्यते। ततः प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यं। शतुरनुमो नद्यजादी इत्यतः नद्यजादी इत्यनुवर्तते। ततः अञ्चेश्छन्दस्य सर्वनामस्थानम् इत्यतः असर्वनामस्थानम् इत्यनुवर्तते। कर्षात् ततो घञोन्त उदात्तः इत्यतः उदात्तः इत्यनुवर्तते। सावेकाचस्तृतीयादिविभक्तिः इत्यतः विभक्तिः इति अनुवर्तते। सूत्रार्थः द्रष्टव्यः। उदात्तस्थाने यः यण् एवं खलु हल् पूर्वः एवं खलु नाम उदात्तः कश्चन अच् अपेक्षितः तस्य स्थाने यः यण् भवति सः अपि यण् कीदृशः हल् पूर्वः। तस्मात् परा नदी नाम नदीसंज्ञकः वर्णः शसादिर्विभक्तिश्च उदात्ता स्यात्। शसादिः च या विभक्तिः भवति तस्मात् परतः सा च उदात्ता भवति इति भावः। समीचीनम्। इति सूत्रस्य अर्थः। क्रमशः उदाहरणानि पश्यामः। व्याख्याता कथयति उदात्तस्वरितयोर्यणः स्वरितोनुदात्तस्य इति प्राप्ते वचनम् इति। ततः अग्रे किं कथयति इति पश्चात् पश्यामः। आदौ मूले यानि उदाहरणानि दृष्टानि तत्र स्वरव्यवस्थाम् अवगच्छामः। चोदयित्री सूनृतानां चोदयित्री सूनृतानाम् इति अस्ति। चुदप्रेरणे इति धातोः णिच् भवति। पुगन्तलघुपदस्य च इत्यनेन लघुपदगुणे सति चोदी इति धातुः सिद्धः भवति अण्यन्तः। ततः त्रिच् भवति चोदीतृ। इडागमः चोदी इतृ। गुणः चोदे इत्र। अयादेशः चोदयितृ इति शब्दः सिद्धः भवति। ततः स्त्रीत्वविवक्षायां ऋन्नेभ्यो ङीपित्यनेन ङीपिति प्रत्ययः भवति चोदयितृ इ। ततः चोदयितृ इत्यत्र अन्ते यः वर्तते ऋवर्णः तस्य स्थाने रेफादेशः भवति चोदयित्री इति सिद्धिः जायते। सम्यक्। तर्हि प्रकृते त्रिच् इति चिदन्ततां भजते। अतः चितः इत्यनेन सूत्रेण यणस्थानीयः ऋवर्णः यतः ऋवर्णस्य स्थाने एव खलु यणवर्णः रेफा आगतः वर्तते एवं खलु तस्य सः चित् स्वरेण अन्तोदात्ततां भजते चितः इत्यनेन। अतः प्रकृते उदात्तः यण् वर्तते। सम्यक्। ततः पूर्वं हल् वर्णः वर्तते तकारः। उदात्तस्थाने यः यण् हल् पूर्वः तस्मात् पूर्वं तकारोपि वर्तते चोदयितृ इति वर्तते। तस्मात् परा नदी। अतः ततः परतः नदीसंज्ञकः वर्णः वर्तते ईकारः। तस्य प्रकृतसूत्रेण उदात्तयणो हल् पूर्वात् इत्यनेन
उदात्तता भवति। ततः शेषनिघातः भवति अनुदात्तं पदमेकवर्ज्यम् इत्यनेन इति भावः। सम्यक्। व्याख्याता किं कथयति? चोदयित्री नत्री, नत्री इति नास्ति, नेत्री इति अस्ति, यतः मूले नेत्री इति अस्ति उदाहरणं। सवित्रे इति तृजन्ताः एते, चितः इति अन्तोदात्तः इति। अस्तु, द्वितीयम् उदाहरणम्, एषा नेत्री इत्यपि पश्यामः। णीयपरापणे इत्यस्मात् तृज इति प्रत्ययः भवति। अत्रापि चित्स्वरेण अन्तोदात्तता भवति। ततः नेत्री, नेतृ इ इत्यवस्थायां ऋवर्णस्य स्थाने रेफः भवति, ततः पूर्वं हल् अपि अस्ति। अतः अस्य नदीसंज्ञकस्य ईकारस्य उदात्तयणो हल् पूर्वात् इत्यनेन उदात्तता भवति। ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघाते सति स्वरव्यवस्था अत्र कृता भवति। ततः अजादिविभक्तौ परतः एताम् उदात्तव्यवस्थाम् उदाहरति, नाम प्रकृतसूत्रोक्त उदात्तव्यवस्थाम् उदाहरति। ऋतं देवाय कृण्वते सवित्रे इति। तत्र सवित्रे, सवितृ इति शब्दः मूलतः भवति। चतुर्थीविभक्तेः एकवचने ङेति प्रत्ययः आयाति। एवं खलु, अयमपि सवितृशब्दः अपि तृजन्तः एव वर्तते इति कृत्वा प्रकृते चित्स्वरः अन्तोदात्तः भवति चितः इत्यनेन। यण् भवति सवितृ ए, सवित्रे। प्रकृते सर्वाणि निमित्तानि सन्ति। यणः पूर्वं तत्र तकारः हल्भूतः वर्तते। परतः ए इति अजादिः विभक्तिः वर्तते। शसादौ च अन्तर्भवति इति कृत्वा उदात्तयणो हल् पूर्वात् इत्यनेन सूत्रेण ङे इत्यत्र यः ए, तस्य तत्र उदात्तता विधीयते। शसादिर्विभक्तिः उदात्ता भवति, ततः शेषनिघातः भवति। एवं खलु इति एतावान् अत्र भवति विशेषः। सम्यक्। ततः व्याख्याता किं कथयति तदधुना पश्यामः। हल् पूर्वात् किं बहुतितवा ब्राह्मण्या। एवं खलु, प्रकृते हलः परतः, नाम हल् पूर्व नास्ति। ब्राह्मण्या एतस्य विषये उच्यते वा इति। णकारात् पूर्वम् अकारः वर्तते। उदात्तस्थाने यः यण्, परन्तु णकारः तु यणिनात् नान्तर्भवति इति चेत् ब्राह्मण्या इति उदाहरणं नास्ति वा इति भाति। बहुतितवा इति उदाहरणमस्ति वा तर्हि? बहुतितवा इत्यत्र च तत्र शेखरे अपि इदमेव प्रत्युदाहृतं वर्तते। हल् पूर्वात् किं बहुतितवा ब्राह्मण्या। बहोर्नैवदिति बहुव्रीहिः अन्तोदात्तः। एवं खलु, अत्रोदात्तस्वरितयोः इति विभक्तिः स्वरिता। अत्र उदात्तस्थानिक नकाराच्चेति वक्तव्यम् इति। अस्तु, तत्र अग्रे अन्ये विचाराः सन्ति। तर्हि बहुतितवा इति भाति उदाहरणम्। उदात्तस्वरितयोः इत्यस्य नैव हल् पूर्वाः इत्यत्र किमुक्तं? बहोर् नैवदिति बहुव्रीहिः अन्तोदात्तः। अस्तु, तर्हि बहुतितौ इति किमपि स्यात् वा? तत्र उकारस्य स्थाने वकारः यणभूतः आगतः स्यात्, आगतः अस्ति। ततः पूर्वं तकारात् परतः विद्यमानः अकारः अस्ति, हल् तु नास्ति इति कृत्वा प्रकृतसूत्रेण उक्ता व्यवस्था प्रकृते न प्रवर्तते इति। यद्यपि इदं प्रत्युदाहरणं मूलेन उक्तं, तथापि व्याख्यायाम् अस्ति इति कृत्वा चर्च्यते। अग्रे किं कथयति? स्त्रीलिङ्गोपादानं नाभावनिवृत्त्यर्थम् इत्यस्ति। तत्र किमुक्तं?
उदात्तस्थाने यः यण् हल्पूर्वः तस्मात् परा नदी इत्युक्तं खलु। तर्हि स्त्रीलिङ्गस्य उपादानं प्रकृते नदीग्रहणसामर्थ्यात् तच्च गतसूत्रादायाति इति एतदर्थम् इति तेन अत्र स्त्रीलिङ्गस्य उपादानो नाम ग्रहणम् अवगन्तव्यं वा इति मम भाति। नाभावनिवृत्त्यर्थं नाम न इत्यस्य निवृत्तिः यथा स्यात् बहु तितवा इत्यादिषु अथवा उक्तेषु उदाहरणेषु। कथयति तनोतेर्डः उः सन्वच्च इति उः क्व बहुतितवा इत्यस्य विषये एव कथयन् अस्ति वा इति। चालनी तित उः पुमान् सत्यं तद्विषये एव कथयति। बहोर्नैवदुत्तरपदभूम्नीति बहुरीहिः अन्तोदात्तः तत्र स्वरितयोः उदात्तस्वरितयोः क्षन्तव्यः उदात्तस्वरितयोर्यणः स्वरितोनुदात्तस्य एवं खलु कथयति। इति विभक्तेः स्वरितत्वम् अन्यस्मिन् सूत्रे नकारग्रहणं च कर्तव्यम् क्षन्तव्यः अस्मिन् सूत्रे नकारग्रहणं च कर्तव्यम् अयं कश्चन भिन्नः विचारः सूत्रसम्बद्धः एव कथयति। पठामः। उदात्तस्थाने यः नकारः ततोपि परस्याः नद्याः उदात्तत्वं वक्तव्यम् इत्यर्थः। तेन किं भवति? तेन वाचाम्पति वाक्पत्नी इति सिद्धम्। अत्र हि पत्या वैश्वर्ये इति पूर्वपदप्रकृतिस्वरस्य न भूवाक्चिद्दिधिषु इति प्रतिषेधात् समासान्तोदात्तत्वे विभाषासपूर्वस्येति नकारे नान्तत्वात् ङीप् अनेन उदात्तः भवति इति उच्यते। इत्यपि उदग्रन्थस्थः एव कश्चन विचारः प्रकृते प्रदत्तः वर्तते। तदेव शेखरे अस्ति। अत्र उदात्तस्थानिकनकाराच्चेति वक्तव्यं वाक्पत्नी इति तत्रत्यः विचारः अत्रापि उद्धृतः वर्तते। भाष्येपि वर्तते इति द्रष्टव्यं स्यादेव, अन्यथा नागेशः तत्र विशेषेण न लिखति अथवा नागेशवचने भाष्याभिप्रायः नूनमेव सन्निहितः भवति इति भावः। अस्तु इति एतावान् विशेषः प्रकृतसूत्रे अस्य च उदाहरणेषु भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। नोङ् इति कथयति। मूले सूत्रं पश्यामश्चेत् नोङ् धातोः इत्यस्ति सूत्रम्। तत्र न इति प्रथमं पदं भवति अव्ययभूतम्। ऊङ् धातोः इति षष्ठीविभक्तेः द्विवचनान्तं भवति। ऊं च धातुश्च ऊं धातु तयोः ऊं धात्वोः समीचीनम्। उदात्तयणो हल्पूर्वात् इति समग्रमपि सूत्रमनुवर्तते। शतुरनुमो न त्यजादि इत्यतः क्वचिदेकदेशोऽप्यनुवर्तते इति न्यायं पुरस्कृत्य अजादिः इत्यनुवर्तते। ततश्च अञ्चेश्छन्दस्य सर्वनामस्थानम् इत्यतः सर्वनामस्थानम् इत्यनुवर्तते। कर्षात् ततो घञोन्दुदात्तः इत्यतः उदात्तः इत्यनुवर्तते। सावेकाचस्तृतीयाद्विभक्तिः इत्यतः विभक्तिः इति च अनुवर्तते। सम्यक् सूत्रार्थः द्रष्टव्यः। शसादय इति व्याख्याता इङ्गितं करोति। मूले पश्यामः। अनयोः यणः परे शसादयः उदात्ताः न स्युः इति। नाम ऊं इति प्रत्ययः यः वर्तते एवं खलु।
तत्सम्बद्धः यः यण् अपि च धातुसम्बद्धः यः यण् ततः परतः असर्वनामस्थान अजादिः विभक्तिः या वर्तते तस्याः उदात्तता भवति इति भावः। एवं खलु तद् व्याख्याता कथयति यद्यपि पूर्वसूत्रे नद्यजादीत्यनुवर्तते तथापि ऊङ् धातोर्यणः परा नदी न सम्भवति इति नानुवर्तते। नाम नदी इत्यस्य अनुवर्तनं प्रकृते न भवति इति भावः। एवं खलु उदाहरणं पश्यामः। ब्रह्मबन्ध्वा इति वर्तते। ऊङः इदम् उदाहरणं वर्तते। एवं खलु व्याख्याता कथयति ऊङ् प्रत्ययस्वरेण उदात्तः तेन सह एकादेशः सोऽप्युदात्तः तस्मात् परस्य उदात्तत्वे प्रतिषेधे उदात्तस्वरितयोर्यणः स्वरितोनुदात्तस्य इति विभक्तिः स्वरिता इति कथयति। ब्रह्मबन्धु इति मूलतः प्रातिपदिकं भवति खलु तस्य प्रत्ययस्वरेण अन्तोदात्तता भवति। एवं खलु ततः तदेव स्त्रीत्वविवक्षायाम् ऊङ् इति प्रत्ययः क्रियते। सवर्णदीर्घः भवति ब्रह्मबन्धु इति भवति टा प्रत्ययः। ततः यण् भवति ब्रह्मबन्ध्वा इति। एवं खलु प्रकृते गतसूत्रेण उदात्तता प्राप्ता भवति परन्तु नोङ् धातोः इत्यनेन तस्य निषेधः क्रियते न इति खलु उच्यते। प्रकृते अयं निषेधः वर्तते। अनयोः यणः परे शसादयः उदात्ताः न स्युः। ब्रह्मबन्ध्वा इत्यत्र यण्वर्णः वर्तते वकारः। ततः परतः शसादिः विभक्तिः या वर्तते सा टा। अतः तस्य उदात्तत्वं न भवति इति भावः इत्यस्ति विषयः। वस्तुतः प्रकृते बन्धुशब्दे उ इति प्रत्ययः भवति खलु तस्य निद्वद्भावोऽपि भवति यदि वयं तत्र बन्धधातोः औणादिकीं व्यवस्थां पश्यामः। नित्यादिर्नित्यमित्यनेन आद्युदात्तता भवति। एवं खलु ततः शेषनिघातेन अत्र विद्यमानः उकारः अनुदात्तः भवति। ऊं प्रत्ययः भवति। ततः ब्रह्मबन्धु ऊ इत्यवस्थायां बन्धु इत्यस्य उकारः अनुदात्तः वर्तते। ऊं च यः वर्तते सः उदात्तः वर्तते। उभयोः एकादेशे नाम सवर्णदीर्घे सति एकादेश उदात्तेन उदात्तः इत्यनेन उदात्ततां भजते। उदात्तस्य स्थाने अत्र यः यणागतः वर्तते एवं खलु ततः परतः असर्वनामस्थानविभक्तिः आ इति नाम टापः आ इति भवति। उदात्तयणः हल् पूर्वात् इत्यनेन उदात्तः प्राप्तः तस्य प्रकृतसूत्रेण निषेधः क्रियते। एवं खलु ततः अनुदात्तौ सुप्पितौ इत्यनेन विभक्तेः यः आकारः सः अनुदात्तः भवति निषेधे सति। तथा उदात्तस्वरितयोर्यणः स्वरितोनुदात्तस्य इति सूत्रेण तत्र स्वरितत्वविधानं भवति इति क्रमशः प्रकृते स्वरव्यवस्था सूक्ष्मतया अवगन्तव्या। व्याख्यातुः अयम् अत्र अभिप्रायः वर्तते इति भावः। सुभ्वे इति अस्ति। सेत् पृश्निः सुभ्वे सम्यक्। व्याख्याता कथयति क्विबन्तस्य कृदुत्तरपदप्रकृतिस्वरेण अन्तोदात्तस्य ओः सुपि इति यण् सम्यक्। एवं खलु सुभू इति शब्दः भवति मूलतः। सुपूर्वकात् बहुधातोः क्विप् प्रत्ययः विधीयते। प्रातिपदिकत्वम् अस्य भवति। भू इति धातुः तु अस्ति एव। कृदुत्तर प्रकृतिस्वरः स्वरद्वारा प्रकृते अन्तोदात्तता भवति। तदग्रे कदाचित् पठिष्यते। ञे प्रत्ययः भवति। ओः सुपि इत्यनेन यण् भवति सुभ्वे। प्रकृते तदेव गतसूत्रेण उदात्तयणो हल् पूर्वात् इत्यनेन उदात्तता प्राप्ता परन्तु नाम ञे इत्यत्र यः एकारः तस्य उदात्तता प्राप्ता भवति परन्तु प्रकृतसूत्रेण तत्र निषेधः क्रियते इति भावः। इत्यस्ति विषयः। प्रकृतेपि निषेधे सति नाम तदेव
अनुदात्तौ सुप्पितौ इत्यनेन एकारः अनुदात्तः भवति। ततः उदात्तस्वरितयोर्यणः स्वरितोऽनुदात्तस्य इत्यनेन यणः परतः एकारः स्वरितः भवति इति स्वरसञ्चारः अत्र अवगन्तव्यः इति एतावान् विशेषः प्रकृत उदाहरणे भवति। अधुना तत्र अग्रिमं सूत्रं वयं पठामः। व्याख्याता अग्रिमसूत्रस्य उदाहरणचर्चां कुर्वन्नस्ति। साक्षात् अव्यवहितमेव अग्रिमं सूत्रम् अधुना पठ्यते। ह्रस्वनुड्भ्यां मतुपु इत्यस्ति। ह्रस्वनुड्भ्याम् इति पञ्चमी विभक्तेः तत्र द्विवचनान्तं पदं भवति। सम्यक्। तत्र ह्रस्वश्च नुट् च ह्रस्वनुटौ ताभ्यां ह्रस्वनुड्भ्यां। सम्यक्। मतुप् इति तु प्रथमान्तम् इत्युक्तमेव। कर्षात् पदो घञोन्तोदात्तः इत्यतः उदात्तः इत्यनुवर्तते। अन्तः इत्यपि अनुवर्तते। अन्तोदात्तात् उत्तरपदादन्यतरस्यामनित्यसमासे इत्यतः तत्र अन्तोदात्तात् इत्यपि अनुवर्तते। सूत्रार्थः द्रष्टव्यः। ह्रस्वान्तात् अन्तोदात्तात् नुटश्च परः मतुबुदात्तः। सम्यक्। ह्रस्वान्तः अन्तोदात्तः तस्मात् अपि च नुट् यः वर्तते ततः परतः यदि मतुप् विहितः वर्तते तस्य मतुपः अचः उदात्तता भवति इति भावः। सम्यक्। उदाहरणानि पश्यामः। व्याख्याता कथयति अब्धिमान् इति। मूले पश्यन्तु। यो अब्धिमान् उदनिमान् इर्यति इत्यस्ति। एवं खलु। तर्हि प्रकृते अब्धिमान् इत्यत्र विचारः क्रियते। व्याख्याता कथयति आपो दीयन्ते अस्मिन्निति कर्मण्यधिकरणे च इति किः। नाम अप इति शब्दः जलार्थकः वर्तते खलु। तत्पूर्वकत्वात् दा धातोः कर्मण्यधिकरणे इत्यनेन कि प्रत्ययः भवति। एवं खलु। अप् दा इ कि इत्यस्य किम् अवशिष्यते इ। आदौ लोप इति च इत्यनेन धातोः आकारस्य लोपः भवति। अब्धि इति जायते। ततः मतु प्रत्ययः भवति अब्धिमत्। सम्यक्। सुप्रत्यय परतः प्रथमाविभक्तेः एकवचने अब्धिमान्। यथा बुद्धिशब्दात् मतुपि बुद्धिमत् शब्दस्य बुद्धिमान् इति प्रयोगः भवति। तद्वत् अब्धिमान् इति प्रयोगः भवति। सम्यक्। ततः तत्र अग्रिममपि प्रातिपदिकमस्ति। उदनिमान् मतुबन्तमेव। नाम अग्रिमं पदं वर्तते अत्रैव उदनिमान्। व्याख्याता कथयति उदनिशब्दः अव्युत्पन्नः। अत्रापि मतुपि कृते उदनि मत् इति शब्दः उदनिमान् इति सिद्ध्यति। प्रकृते यः मतुः विहितः वर्तते सः ह्रस्वान्तात् विहितः वर्तते। गतसूत्रे अपि अब्धिमान् इत्यत्र यः मतुः विहितः सोऽपि ह्रस्वान्तात् वर्तते इति कृत्वा ह्रस्वनुड्भ्यां मतुप् इत्यनेन मतुप् इत्यनेन यः लब्धः वर्तते सूत्रे मान् इति एतावान् भागः प्रथमाविभक्तेः एकवचने तस्य यः आकारः तस्य उदात्तता भवति। ततः तत्र अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति। इत्यस्ति। उभयत्र शेषनिघातः अवगन्तव्यः। तत्र यो अब्धिमान् उदिमान्। यो
इत्यत्र विद्यमानः ओकारः सः उदात्तः भवति। अतः तत्र ततः परतः विद्यमानस्य उद्यमान इत्येतस्य अनुदात्तभूतस्य अ इत्यस्य उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं भवति। एवम् उभयत्र ततः परम् आतोटिनित्यम् इत्यनेन अनुनासिकविधानमपि अवगन्तव्यम् इति ह्रस्वान्तात् अन्तोदात्तात् उदाहरणं पठितम्। उदाहरणद्वयं पठितम्। अब्दिमान् उदनिमान् इति। प्रकृते व्याख्याता किं कथयति इति पश्यामः। अस्य घृतादित्वात् अन्तोदात्तत्वम् उदनीति शब्दस्य अन्तोदात्तत्वं बोध्यम्। अन्यथा युताण्यन्तानाम् इति फिट्सूत्रं खलु इति द्वितीयस्य उदात्तत्वं प्रसज्येत। मतुवसुरुसम्बुद्धौ छन्दसि इति रुः आतोटनित्यमिति अनुनासिकः नाम प्रयोगद्वयेपि यः नकारः वर्तते तस्य अनुनासिकविधानम् एवमत्र अवगन्तव्यं। सम्यक्। ततः अग्रे किमुच्यते इति पश्यामः। नुटः इति कथयति। नाम नुटमादाय उदाहरणमुच्यते इति भावः। नाम नुटः परतः उदाहरणमुच्यते। उक्तं खलु ह्रस्वान्तात् अन्तोदात्तात् नुटः च परः मतुः उदात्तः। तर्हि नुटः परतः मतुपः उदाहरणं पश्यामः। व्याख्याता कथयति अक्षिशब्दान् मतुप् अस्ति दद्धिः सख्यक्षणाम् अनुदात्तः अनङ् भवति। एवं खलु अक्षन् मत् छन्दस्सु दृश्यते इति अनङ् तत्र छन्दस्यपि दृश्यते इति उच्यते। क्व अस्ति दधि इत्यत्र अतः अनङ् भवति। ततः अक्षन् एवं खलु अक्षन् मत् खलु ततः अनो नुट् व्याख्याता कथयति अनो नुट् इत्यस्य असिद्धत्वात् पूर्वन्न लोपः। ततः भूतपूर्वगत्या मतुपो नुट् नाम अक्षन् मत् इत्यत्र नकारस्य लोपः आदौ भवति। ततः भूतपूर्वगतिमाश्रित्य नुट् भवति। अक्षन्मत् ततः मादुपधायाश्चितिवत्वम् अक्षन्वत् एवं खलु णत्वं भवति। अक्षण्वत् इति प्रातिपदिकं भवति। प्रथमाविभक्तेः बहुवचने अक्षण्वन्तः इति वर्तते। प्रकृते ह्रस्वनुट्भ्यां मतुपित्यनेन मत् इत्यस्य वकारात् परतः यः अकारः वर्तते तस्य उदात्तता भवति। ततः अनुदात्तं पदमेकवर्जम् इति भवति। अक्षण्वन्तः कर्णवन्तः सखायः इति समग्रं मन्त्रांशं दत्तवान् मूले। विचारस्तु अक्षण्वन्तः इति उदाहरणे एव वर्तते इति भावः। सम्यक्। अग्रे किं कथयति व्याख्याता ईषुरिति एतद् मूले क्वागतम् अन्तोदात्तात् किं मा त्वा विददिषु मान् स्वरविधौ व्यञ्जनम् अविद्यमानवत् इत्येतदत्र न मरुत्वानिन्द्र नियुत्वान् वायवा गहि रे शब्दाश्च रेवान् इन्द्रे तः। तर्हि ईषुरिति क्व कथयन्नस्ति एषः। विददिषु मान् इत्यत्र ईषुमान् इति यदुक्तं खलु तद्विषये एषः कथयन्नस्ति। अस्तु पश्यामः। प्रत्युदाहरणमिदं वर्तते। किं कथयति मूले अन्तोदात्तात् किं मा त्वा विददिषु त्वा विदत् ईषुमान्। प्रकृते ईषुमान् इत्यत्र चर्चा वर्तते। व्याख्याता कथयति धान्ये नित् इत्यधिकारे इषः किच्च इति उप्रत्ययान्त आद्युदात्तः इषु शब्दः तस्मात् परः मतुब् अनुदात्तः एव।
इत्यस्ति। अतः तस्मात् परः मतुप् अनुदात्तः एव इत्युच्यते। नाम अन्तोदात्तता इषु इति शब्दस्य न लभ्यते इति कृत्वा प्रकृतसूत्रेण उक्ता या व्यवस्था मतुपुदात्तः स्यात् इति तन्न भवति। शेषनिघातेन तस्य अनुदात्तता एव भवति इति भावः। विषयः किच्च इति उणादिषु तत्र प्रथमे पादे अस्माभिः विस्तरेण पठितमेव अस्ति। एवं खलु। अग्रे कश्चन विचारः प्रकृते वर्तते। तर्हि इषुमान् इत्यत्र विचारः अवगतः खलु। विदत् इषुमान्, विददीषुमान् इत्यत्र नाम प्रत्युदाहरणं कथमिदं सम्भवति, कथञ्च प्रकृतिसूत्रस्य प्रसक्तिर्न भवति इत्येष विषयः स्पष्टश्चेत् अग्रिमस्य विषयस्य इदानीं स्पष्टता प्राप्येत। तदर्थं व्याख्याता अवतरणिकां निबध्नन् वर्तते। कथयति ननु मरुतः अस्य सन्ति इति मरुत्वान् अत्र मतुब् उदात्तत्वं प्राप्नोति। मरुत्वान् यतः ह्रस्वान्तात् अन्तोदात्तात् नुटः परः मतुप् उदात्तः। कथं प्राप्नोति इति पश्यामः। मरुत्वान् इति यद्यपि ह्रस्वान्तात् परतः मतुपः मकारः प्रकृते नास्ति, मतुप् नास्ति, मध्ये तकारेण व्यवधानमस्ति खलु। अतः व्यञ्जनम् अविद्यमानवत् तेन कारणेन। अस्तु पश्यामः। अत्र मतुप् उदात्तत्वं प्राप्नोति मृग्रोरुतिः इत्युति प्रत्यये। प्रत्ययस्वरेण मरुच्छब्दस्य अन्तोदात्तत्वात् तस्य अन्तोदात्तत्वं भवति। न च तकारेण व्यवधानं कुतः? स्वरविधौ व्यञ्जनस्य अविद्यमानत्वात्। व्यञ्जनं तु स्वरविधौ न भवति, न परिगण्यते एव खलु। अतः तकारेण व्यवधानं नास्ति इति न वक्तव्यम्। अतः मरु इति ह्रस्वान्तता तस्य भवत्येव। अतः अन्तोदात्तत्वात् च परतः मतुपः उदात्तता स्यात्। अत आह स्वरविधाविति। मूले पश्यन्तु। स्वरविधौ व्यञ्जनम् अविद्यमानवत् यतो नावः इति एतेन ज्ञापकेन खलु इदम् उक्तं। स्वरविधौ व्यञ्जनम् अविद्यमानवत् इत्येतदत्र न, नाम अत्र इदं न प्रवर्तते। एवं खलु। मरुत्वानिन्द्र नियुत्वान् वायवागहि। परन्तु एतदत्र न प्रवर्तते इत्यत्र ज्ञापकम् अथवा किमपि वक्तव्यं खलु, नाम कथं न प्रवर्तते इति। अपि च क्वचिदत्र पाठः एवं दृश्यते। स्वरविधौ व्यञ्जनम् अविद्यमानवदित्येतद् अत्र नेष्यते इत्यत्र न इति यद् वर्तते तत्र नेष्यते इति कृतं। एवं रीत्या यदि वचनं क्रियते तर्हि तु अस्तु। भाष्ये किमपि वार्तिकत्वेन वा अथवा सिद्धान्तत्वेन वा एषः विषयः उक्तः वर्तते, अतः वक्तुं शक्यते। नेष्यते इति व्याख्याता कथयति। कथयन्नस्ति व्याख्याता। समासस्य इति सूत्रे मरुत्वान् इत्यत्र ह्रस्वनुड्भ्यां मतुप् इति स्वरः प्राप्नोति इति दोषम् उद्भाव्य हल् स्वरप्राप्तौ इति भाष्योक्तेरिति भावः। एवं भाष्यं पुरस्कृत्यैव प्रकृते न प्रवर्तते इत्येव तत्र उच्यते। सम्यक्। मरुत्वानिन्द्रः अपि च नियुत्वान् वायवा। नियुत्वान् इति वर्तते। अत्रापि मतुप ह्रस्वः यः वर्तते यकारात् परतः उकारः, वान् इत्यत्र मतुप् च यः वर्तते तस्य वत्वं खलु भवति, तत्र तकारेण व्यवधानं भवति इति कृत्वा। अपि च उक्तं यद्वचनं किं स्वरविधौ व्यञ्जनमविद्यमानवदित्ये तत्र नेष्यते इत्यनेन वचनेन प्रकृते व्यवधानकारणात् प्रकृतसूत्रेण मतुप् उदात्तः न भवति इति भावः। इति एतावान् अस्ति अस्मिन् सूत्रे विशेषः। तत्र अग्रे प्रकृते
वार्तिकं किञ्चन वर्तते। तद्वार्तिकं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलम्। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरिदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र प्रत्ययस्वरप्रकरणस्यास्य अस्माकं क्रमे तृतीय एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।